दवीयो अपापदवीयो दवीयो अपसेध सेधा पदवीयो दवीयो अपसेधा अपसेध सेधा पापसेध शत्रून् शत्रून् सेधा पापसेध शत्रून् सेध शत्रून् शत्रून् सेध सेध शत्रून् शत्रूनिति शत्रून् आक्रन्दय क्रन्दयाक्रन्दय बलं बलं क्रन्दयाक्रन्दय बलम् क्रन्दय बलं बलं क्रन्दय क्रन्दय बलमोज ओजो बलं क्रन्दय क्रन्दय बलमोजः
बलमोज ओजो बलं बलमोजो नो न ओजो बलं बलमोजो नः ओजो नो न ओज ओजो न आन ओज ओजो न आनो न आधा धा आनो न आधा आधा धा आधा निर्निर्धा आधानिः धा निर्निर्धा धानिष्टनिः स्तनिः निर्धा धानिष्टनिः निष्टनिः स्तनिः निर्निष्टनिः दुरिता दुरिता स्तनिः निर्निष्टनिः दुरिता स्तनिः दुरिता दुरिता स्तनिः स्तनिः दुरिता बाधमानो बाधमानो दुरिता स्तनिः स्तनिः दुरिता बाधमानः दुरिता बाधमानो बाधमानो दुरिता दुरिता बाधमानः दुरितेति दुहिता बाधमान इति बाधमानः अपप्रोथ प्रोथा पाप प्रोथ दुन्दुभे दुन्दुभे प्रोथा पाप प्रोथ दुन्दुभे प्रोथ दुन्दुभे दुन्दुभे प्रोथ प्रोथ दुन्दुभे दुच्छुनान् दुच्छुनान् दुन्दुभे प्रोथ प्रोथ दुन्दुभे दुच्छुनान् दुन्दुभे दुच्छुनान् दुच्छुनान् दुन्दुभे दुन्दुभे दुच्छुनागो इत इतो दुच्छुनान् दुन्दुभे दुन्दुभे दुच्छुनागो इतः दुच्छुनागो इत इतो दुच्छुनान् दुच्छुनागो इत इन्द्रस्येन्द्रस्येतो दुच्छुनान् दुच्छुनागो इत इन्द्रस्य इत इन्द्रस्येन्द्रस्येत इत इन्द्रस्य मुष्टिर्मुष्टिरिन्द्रस्येत इत इन्द्रस्य मुष्टिः इन्द्रस्य मुष्टिर्मुष्टिरिन्द्रस्येन्द्रस्य मुष्टिरस्यसि मुष्टिरिन्द्रस्येन्द्रस्य मुष्टिरसि मुष्टिरस्यसि मुष्टिर्मुष्टिरसि वीडयस्व वीडयस्वासि मुष्टिर्मुष्टिरसि वीडयस्व असि वीडयस्व वीडयस्वास्यसि वीडयस्व वीडयस्वेति वीडयस्व आमोरमोरामोरजा जामोरामोरजा अमोरजा जामोरमोरज प्रत्यावर्तय प्रत्यावर्तय जामोरमोरज प्रत्यावर्तय अज प्रत्यावर्तय प्रत्यावर्तय जाज प्रत्यावर्तयेमा इमाः प्रत्यावर्तय जाज प्रत्यावर्तयेमा प्रत्यावर्तयेमा इमाः प्रत्यावर्तय प्रत्यावर्तयेमाः केतुमत्केतुमदिमाः प्रत्यावर्तय प्रत्यावर्तयेमाः केतुमत् प्रत्यावर्तयेति प्रति आवर्तय इमाः केतुमत्केतुमदिमा इमाः केतुमद्दुन्दुभिर्दुन्दुभिः केतुमदिमा इमाः केतुमद्दुन्दुभिः केतुमद्दुन्दुभिर्दुन्दुभिः केतुमत्केतुमद्दुन्दुभिर्वावदेति वावदेति दुन्दुभिः केतुमत्केतुमद्दुन्दुभिर्वावदेति केतुमदिति केतुमद् दुन्दुभिर्वावदेति वावदेति दुन्दुभिर्दुन्दुभिर्वावदेति वावदेतीति वावदेति समश्वपर्णा अश्वपर्णाः सगो समश्वपर्णाश्चरन्ति चरन्त्यश्वपर्णाः सगो समश्वपर्णाश्चरन्ति अश्वपर्णाश्चरन्ति चरन्त्यश्वपर्णा अश्वपर्णाश्चरन्ति नो नश्चरन्त्यश्वपर्णा अश्वपर्णाश्चरन्ति नः अश्वपर्णा इत्यश्वपर्णाः चरन्ति नो नश्चरन्ति चरन्ति नो नरो नरो नश्चरन्ति चरन्ति नो नरः नो नरो नरो नो नो नरोऽस्माकमस्माकं नरो नो नो नरोऽस्माकम्
नरोऽस्माकमस्माकन्नरो नरोऽस्माकमिन्द्रेन्द्रास्माकन्नरो नरोऽस्माकमिन्द्रा अस्माकमिन्द्रेन्द्रास्माकमस्माकमिन्द्ररथिनो रथिन इन्द्रास्माकमस्माकमिन्द्ररथिनः इन्द्ररथिनो रथिन इन्द्रेन्द्ररथिनो जयन्तु जयन्तु रथिन इन्द्रेन्द्ररथिनो जयन्तु रथिनो जयन्तु जयन्तु रथिनो रथिनो जयन्तु जयन्त्विति जयन्तु वसन्ते नर्तुना देवाः वसवस्त्रिवृतास्तुतम् रथन्तरेण तेजसा हविरिन्द्रेवयो दधुः ग्रीष्मेण देवा ऋतुना रुद्राः पञ्चदशे स्तुतम् बृहता यशसा बलम् हविरिन्द्रेवयो दधुः वर्षाभिर्ऋतुनादित्याः स्तोमे सप्तदशे स्तुतम् वैरूपेण विशौजसा हविरिन्द्रेवयो दधुः शारदे नर्तुना देवाः एकविंशरुभवस्तुतम् वैराजेन श्रिया श्रियम् हविरिन्द्रेवयो दधुः हेमन्ते नर्तुना देवाः मरुतस्त्रिणवे स्तुतम् बलेन शक्वरीः सह हविरिन्द्रेवयो दधुः शैशिरेणर्तुना देवाः त्रयस्त्रिगोषे मृतग्स्तुतम् सत्येन रेवतीः क्षत्रम् हविरिन्द्रेवयो दधुः श्रियमेवावरुन्धे शीते वाते पुनर्निवेत्याः क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणी तटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। నల్లని మేని నగవు చూపులవాడు నల్లని మేని నగవు చూపులవాడు తెల్లని కన్నుల దేవుడు నల్లని మేని నగవు చూపులవాడు తెల్లని కన్నుల దేవుడు
నగవు చూపులవా అలర చంచలమైన ఆత్మలందుండని అలవాటు చేసెని ఉయ్యాల అలర చంచలమైన ఆత్మలందుండని అలవాటు చేసెని ఉదయస్తశైలం మండలము మోచే ఉయ్యాల ఉదయస్తశైలం మండలము మోచే అదన ఆకాశపథము అడ్డదూలం వైన అదన ఆకాశపథము అడ్డదూలం వైన అఖిలం నిండేని ఉయ్యాల అలర చంచలమైన అలవాటు చేసెని ఉయ్యాల పదిలముగ వేదములు బంగారు చేరులై పట్టి వేరపై తోచే ఉయ్యాల వదలకిటు ధర్మదేవత పీఠమై మిగుల వర్ణింపనరుదాయే ఉయ్యాల అలర చంచలమైన ఆత్మ
వరో